नो अर्षति सहस्रधारो अत्याविः वायोरिन्द्रस्य निष्कृतम् पवमानमवस्य वो विप्रमभिप्रगायत सुष्वाणम् देववीतये पवन्ते वाजसातये सोमाः सहस्रपायसः ऋणाना देववीतये उत नो वाजसातये पवस्व बृहतीरिषाः जुमदिन्दो सुवीर्यम् तेन सहस्रिणम् रयिम् पवन्तामासु वीर्यम् सुवाना देवास इन्दवः अत्यागियानानहेतृभिरसृग्रम् वाजसातये विवारवव्यमाशवाः वाश्रा अर्षन्तीन्दवोऽभिवत्सन्नधेनवाः तधन्विरेगभस्त्योः दुष्ट इन्द्राय मत्सरः पवमानकनिक्रदत् विश्वा अपद्विषो जहि नवघ्रन्तो अराम्नः पवमानाः स्मदृशाः यो नावृतस्य सीदत परिप्रासिष्य तत्कविः सिन्धोरूर्मावधिश्रितः कारम् बिभ्रत्पुरुस्पृहम् गिरायति सबन्धवः पञ्चव्राताः अपस्यवाः परिष्कृण्वन्ति धर्मसिम् आदस्य शुष्मिणो रसे विश्वे देवा मत्सत यदि गोभिर्वसायते ऋणानो विधावति जहच्छर्याणि तान्वा अत्रासञ्जिघ्रते युजा नप्तिभिर्यो विवस्वतः शुभ्रो नमावृजेयुवा गाः कृण्वानो न निर्निजुम् अतिश्रितीतिरश्चताः कव्याजिगात्यन्व्या पग्नुमीयर्तियम् विदे अभिक्षपः समग्मतमर्जयन्ति ऋषस्पतिम् पृष्ठा गृह्णत वाजिनाः परे दिव्यानि वर्मृषद्विश्वानि सोमपार्थिवा वसूनि याह्यस्मयुः धिजायात्यन्व्याशूरो रथेभिराशुभिः गच्छन्निन्द्रस्य निष्कृतम् एष पुरोधिजायते बृहते देवतातये यत्रामृता आस आसते एष हितो विनीयतेऽन्तः शुभ्रावतापथा यदि तुञ्जन्ति भूर्णयः एष शृङ्गाणि दोधुवच्छिषीते यूर्थ्यो ओ वृषा नृम्ना दधा नवोजसा एष रुक्मिभिरीयते वाजी शुभ्रेभिरंशुभिः ततिः सिन्धूनाम् भवन् एष वसूनि पिब्दना परुषाय जिवाङ्गति अपशादेषु गच्छति एतम् व्रजन्ति मर्जमुपद्रोणेष्वाजवाः प्रचक्राणम् बहीरिषाः एतमुत्यन्दशक्षिपो व्रजन्ति सप्तधीतयाः स्वायुधम् मदिन्तमम् प्रते सोतारवोण्यो ओरसम्मदाय घृष्वये सर्गो न तक्त्येतशः क्रत्वा दक्षस्य रथ्यमपोवसा नमन्धसा घोषामण्वेषु सश्चिम अनप्तमप्सु तुष्टरम् सोमम् पवित्र आसृज नीहीन्द्राय पातवे प्रपूनानस्य चेतसा सोमः पवित्रे अर्षति क्रत्वा सधस्थमासदत्
प्रत्वा नमोऽभिरिन्दवगिन्द्रसोमा असृक्षत महेभराजकारिणाः पुनानो रूपे अव्यये विश्वा अर्षन्नभिश्रियाः शूरो न गोषु तिष्ठति दिवो न सानोऽपिप्युषीधारा सुतस्य वेधसाः वृथा पवित्रे अर्षति त्वं सोमविपश्चितं तना पुनान आयुषु अव्यो वारं विधावसि प्रलिम्नेनेव सिन्धवो घ्नन्तो वृत्राणि भूर्णयः सोमा असर्ग्रमाशवाः अभिसुवानासगिन्दवो वृष्टयः पृथिवीमिव इन्द्रं सोमासो अक्षरन् अत्यूर्मिर्मत्सरो मदः सोमः पवित्रे अर्षति विघ्नं रक्षांसि देवयुः आकलशेषु धावति पवित्रे परिषिच्यते उक्थैर्यज्ञेषु वर्धते अतित्रे सोमरोचनारोहन्नभ्राजसे दिवम् इष्णन्सूर्यन्न चोदयः अभिविप्रा अनोशतमूर्धन्यज्ञस्य कारवाः तथा नाश्चक्षसि प्रियम् तमुत्वा वाजिनन्नरोऽधिभिर्विप्रा अपस्यवाः मृजन्ति देवतातये मधोर्धारामनुक्षरतीव्रः सधस्तमासदः चारुर्वृताय पीतये परीसुवानो गिरिष्ठाः पवित्रे सोमो अक्षाः मदेषु सर्वथा आसि त्वं यत्प्रस्त्वं कविर्मधुः प्रजातमन्धसः मदेषु सर्वथा आसि तव विश्वे सजोषसो देवासः पीतिमाशत मदेषु सर्वथा आसि आयो विश्वा निवार्यावसो निहस्तयोर्दधे मदेषु सर्वथा आसि यजिमे रोदसी मही सम्मातरे एव दोहते मदेषु सर्वथा आसि पर्यो रोदसी बुभे सद्यो वाजेभिरर्षति मदेषु सर्वथा आसि स्वशुष्मी कलशेष्वा पुनानो आचिक्रदत् मदेषु सर्वथा आसि यत्सोमचित्रमुख्यं दिव्यं पार्थिवं वसु तन्नः पुनान आभर युवं ह्यस्थस्वर्पति इन्द्रश्च सोमगोपति ईशानापिप्यतन्धियाः वृषा पुनान आयुषस्तनयन्नधि बर्हिषि हरिः संयो निवासदत् अवावशन्तधीतयो वृषभस्याधिरेतसि सोनोर्वत्सस्य मातराः विद्वषण्यन्तीभ्यः पुनानो गर्भमादधात् याः शुक्रं दुहते पयाः उपशिक्षापतस्थुषोऽभियसमाधेहि शत्रूषु पवमानविदारयिम् निशत्रोः सोमवृष्ण्यम् निशुष्मन्निवयस्तिर दूरे वा आसतो अन्ति वा प्रकविर्देववीतयेभ्यो वारेभिरर्षति साह्वान् विश्वा अभिस्पृधाः सहिष्माजरितृभ्य आवाजङ्गोमन्तमिन्दति पवमानः सहस्रिणम् परिविश्वानि चेतसा मृषसे पवसे मती स नः सोमश्रवो विदः अभ्यर्ष बृहद्यशो मघवद्भ्यो ध्रुवं रगिम् इषं स्तोत्रभ्य आभर
त्वम् राजे वसुव्रतो गिरः सोमा विवेशिथ पुनानो वह्ने अद्भुत स वह्निरप्सु दुष्टरो मृज्यमानो गभस्त्योः सोमश्च मोषु सीदति रेणुर्मखोनमम् हयुः पवित्रम् सोम गच्छसि दधः स्तोत्रे सुवीर्यम् वन्तीन्दवः सोमागिन्द्राजघृष्वयः वत्सरासस्वर्विदाः प्रवृण्वन्तो अभियुजः सुष्वगेव रिपोविदाः स्वयम् स्तोत्रे वायस्कृताः वृथा क्रीडन्तगिन्दवः सदस्थमध्ये कमित् सिन्धोरोर्माव्यक्षरन् एते विश्वा निवार्या पवमानास आशत हितान सप्तयो रथे आस्मिन् पिशङ्गमिन्दवो दधाता वेनमादिशे यो अस्मभ्यमरावा रघुर्नरथ्यन्नवम् दधाता केतमादिशे शुक्राः पवध्वमर्णसा केतपुत्ये अवीव शङ्काष्ठाम् वाजिनो अक्रत सतः प्रासा विशम्बतिम् एते सोमास आशवो रथा आजिपप्रवाजिनाः सर्गा सृष्टा आहेशत एते वाता आजिवो रवः पर्जन्यस्येव वृष्टजाः अग्नेरीव भ्रमावृथा एते पूता विपश्चितः सोमा आसो दध्याशिरः विपाव्या नशुद्धियाः एते मृष्टा अमर्त्याः सस्रवांसो न शश्रवुः युयक्षन्तः पथोरजाः एते पृष्ठा निरोधसोर्विप्रयन्तो व्यानशुः उतेदमुत्तमम् रजाः तन्तुम् तन्मानमुत्तममनुप्रवत आशत उतेदमुत्तमायम् त्वम् सोमपणिभ्य आवसुगव्या निधारयः ततम् तन्तुमचिक्रदः सोमा असृग्रमाशवो मधोर्मदस्य धारया अभिविश्वा निकाव्या अनुप्रत्नास आयवः पदन्नवीयो अक्रमुः रुचेजानन्दसूर्यम् आपवमाननो भरार्यो अदाशुषो गयम् कृधि प्रजावतीरिषाः अभिसोमास आयवः पवन्ते मध्यम् मदम् अभिकोशम् मधुश्च्युतम् सोमो अर्षति धर्णसिर्दधान इन्द्रियम् रसम् सुवीरो अभिषस्तिपाः इन्द्राय सोमपवसे देवेभ्यः सधमाद्याः इन्दो वायुम् सिशाससि तस्य पीत्वा मदानामिन्द्रो वृत्राण्यप्रति जघान जघनच्चनु सोमा आसो अधन्विषः पवमानास इन्दवः श्रीणाना अक्सुमृञ्जत अभिगावो अधन्विषुरापो न प्रवतायतीः पुनाना इन्द्रमाशत प्रपावमानधन्वसि सोमेन्द्राय पातवे नृभिर्यतो विनीयसे
त्वम् सोमनृमादनः पवस्व दर्शनी सहे स्वस्तिर्यो अनुवाद्याः इन्दो यदद्रेभिः सुतः पवित्रम् परिधावसि अरविन्द्रस्य धाम्ने पवस्व वृत्रहन्तमोत्थेभिरनुवाद्याः ऋतिः पावको अद्भूतः ऋतिः पावकमुच्यते सोमः सुतस्य मध्वाः देवावीरघशंसः पवस्व दक्षसाधनो देवेभ्यः पीतगे हरे वरुभ्यो वाजवे मदाः पवमानधियाशितो ओभियो निङ्कनिक्रदत् धर्मणा वायुमावीश सन्देवैः शोभते वृषा कविर्यो नावधिप्रियः वृत्रः देववीतमः विश्वारूपाण्या विशन्तु नानो याति हर्यतः यत्रामृता स आसते अरुषो जनयन् गिरः सोमः पवत आयुषक् इन्द्रम् गच्छन् कविक्रतुः आपवस्वमदिन्तमपवित्रम् धारया कवे अर्कस्य योनिमासदम् तमवृक्षन्तवाजिनमुपस्थे अदीते रथि विप्रासो अन्व्याधिया तङ्गावो अभ्यनोशतसहस्रधारमक्षयितम् इन्दुम् धर्तारमादिवः तम् मेधाम् मेधया कम्पवमानमथिद्यवि धन्नसिंभूरिधायसम् तमह्यन्भुरिजोऽर्धिया संवसानम् विवस्वतः पतिम् वाचो अदाभ्यम् तम् सा नावधिजामयो हरिम् हिन्वन्त्यद्रिभिः हर्यतम् भूरि चक्षसम् तन्पा हिन्वन्ति वेधसः पवमानगिरावृधम् इन्दविन्द्रायमत्सरम् कविरभिष्टुतः पवित्रे अधीतोषते पुमानोऽघ्रन्नपसृधाः एष इन्द्राय वायवे स्वर्ग्यत्परीषिच्यते पवित्रे दक्षसाधनः एष नृभिर्विनीयते दिवो मूर्धा वृषाः सुतः सोमो वनेषु विश्ववित् एष कव्युरचिक्रदत्पवमानो हिरण्ययुः इन्दुः सत्राजिदस्तृतः एष सूर्येण हासते पवमानो अधिद्यवि पवित्रे वत्सरो मदाः एष शुष्म्यासिष्यदन्तरिक्षे वृषा हरिः पुनान इन्दुरिन्द्रमा एष वाजीहितो नृभिर्विश्वविन्मनसस्पतिः अव्यो वारम् विधावति एष पवित्रे अक्षरत्सोमो देवेभ्यः सुतः विश्वाधामा अन्याविशन् एष देवः शोभायते धियो नावमर्त्यः वृत्रः देववीतमः एष वृषाकनिक्रदद्दशभिर्जामिभिर्यतः अभिद्रोणानि धावति एष सूर्यमरोचगत्पवमानो वितर्षणिः विश्वाधामानि विश्ववित् एष शुष्म्यदाभ्यः सोमः पुनानो अर्षति देवावीरघशंसः प्रास्य धारा अक्षरम् वृष्णः सुतस्योजसा देवान् अनुप्रभूषतः सप्तिम् व्रजन्ति वेधसो गृणन्तः कारवो गिरा ज्योतिर्व्यज्ञानमुख्यम् उषः सोमतानीते पुनानाय प्रभूवसो वर्धा समुद्रमुख्यम् विश्वावसो निसञ्जयन्तवस्वसो वधारया
किन्नद्वेषांसि सद्र्यक् रक्षासु नो अररुषस्वनात्समस्य कस्यचित् निदो यत्र मुमुत्महे केन्दोपार्थिवम् रयिम् दिव्यम् तवस्वधारया युवन्तम् शुष्ममाभर प्रधारा अस्य शुष्मिणो वृथा अपवित्रे अक्षरन् नानो वाचमिष्यति इन्दुर्हि जानः सोत्रभिर्मृज्यमानः कनिक्रदत् यर्तिमग्नमिन्द्रियम् आनः शुष्मम् दृशाह्यम् वीरवन्तम् पुरस्पृहम् पवस्वसो वधारया प्रसोमो अतिधारया पवमानो असिष्यदत् अभिद्रोणा अन्यासदम् अप्सु त्वा मधुमत्तमम् हरिम् हिन्वन्त्यद्रिभिः इन्दविन्द्राय पीतये सुनोता मधुमत्तमम् सोममिन्द्राय वज्रिणे चारुम् श्रद्धाय मत्सरम् पसोमासस्वाध्या अपवमानासो अक्रमुः अयम् कृण्वन्ति चेतनम् दिवस्पृथिव्या अधिभवे इन्दोद्यम् न वर्धनः भवा वाजानाम् पतिः तुभ्यम् वाता अभिप्रियस्तुभ्यवर्षन्ति सिन्धवः सोमवर्धन्ति ते महाः आप्यायस्व समेतु ते विश्वतः सोमवृष्ण्यम् भवा वाजस्य सङ्गथे तुभ्यम् गावो घृतम् पयो बभ्रो ददुह्रे अक्षीतम् वर्षिष्ठे अधिसानवि स्वायुधस्य ते सतो भुवनस्य पते वयम् इन्दो सखित्वमुष्मसि सोमासोमदच्युतः श्रवसेनो मघोनाः सुता विदथे अक्रमुः आदीन्द्रितस्य जोषाणो हरिम् हिन्वन्त्यद्रिभिः इन्द्वमिन्द्राय पीतये आदीम् हंसो यथा गणम् विष्टस्यावीव सन्मतिम् अत्यो न गोभीरज्यते उभे सोमावचकशन्मृगो न तक्तो अर्षसि सीदन्मृतस्य योनिमा अभिगावो अनुशतयोषाचारमिव प्रियम् अगन्नाजिम् यथा हितम् अस्मेधे हि द्युमद्यशो मघवद्भ्यश्च मह्यम् च सनिम् मेधामुतः श्रवाः सोमासो विपश्चितोपान्नयन्त्योर्मयाः पनानि महिषा इव अभिद्रोणानि बभ्रवः शुक्रारतस्य धारया वाजम् गोमन्तमक्षरन् सुता इन्द्राय वाजवे वरुणाय मरुद्भ्याः सोमार्षन्ति विष्टावे तिस्रो वाच उदीरते गावो मिमन्ति धेनवाः हरिरेति कनिक्रदत् अभिब्रह्मीरनोषतयः वीरृतस्य मातराः मर्मज्यन्ते दिवः शिशुम् नागः समुद्रांश्च चतुरोऽस्मभ्यम् सोमविश्वताः आपवस्वसहस्रिणाः प्रसूवानो धारजातनेन्दुर्हिन्वानो अर्षति प्रजदृढाव्योजसा सुत इन्द्राय वाजवे वरुणाय मरुद्भ्याः सोमो अर्षति विष्णावे वृषाणम् वृषाभिर्यतम् शृण्वन्ति सोममद्रिभिः
दुहन्ति शक्मानापयाः भुवत्रितस्य मर्ज्यो भवदिन्द्राय मत्सरः संरूपैरज्यते हरिः अभिवृतस्य विष्टपम् दुहते वृष्णीमातरः चारुप्रियतमम् हविः समे नमः हृतायुमा गिरो अर्षन्ति सस्रुताः धेनोर्वाश्रो आवीवशत् आनः पवस्वधारया पवमानरयुम् पृथुम् यजाज्योतिर्विदासीनः इन्दो समुद्रमीङ्खय पवस्व विश्वमेजय रायो धत्ता नवोजसा तया वीरेण वीरवोभिश्चामवृतम् क्षराणो अभिवार्यम् प्रवाजमिन्दूरिश्चति दिशा संवाजसा ऋषिः कृता वेदान आयुधा तङ्गेर्भिर्वाचमेङ्खजम् तु नानम्बा आसयामसि सोमञ्जनस्य गोपतिम् विश्वो यस्य व्रते जनो दाधारधर्मणस्पतेः पुनानस्य प्रभुवासोः असर्जिरच्छो यथा पवित्रे चम्बोः सुतः काश्मन् वाजीन्यक्रमीत् सवह्निः सोमजाग्रभिः पवस्वदेव वीरति अभिकोशम् मधुश्च्युतम् स नो ज्योतिंशिपूर्व्यपवमानविरोचय क्रत्वे दक्षायनो हिनो शुम्भमानरतायुभिर्नृज्यमानो गभस्त्योः पवते वारे अव्यये स विश्वादाशुषे वसु सोमो दिव्यानि पार्थिवा पवतामान्तरिक्षा आदिवस्पृष्टमश्वयुर्गव्यजुः सोमरोहसि वीरयुश्च वसस्पते ससुतः पीतके वृषा सोमः पवित्रे अर्षति विघ्नम् रक्षांसि देवयुः स पवित्रे विचक्षणो हरिरर्षति धर्मसिः अभियोनिङ्कनिक्रदत् स वाजीरोचनादिवः पवमानो विधावति क्षोहावारमव्ययम् सत्रितस्याधिसानाविपवमानो अरोचयत् जामिभिः सूर्यम् सह सवृत्रः वृषा सुतो वारिभो विददाभ्यः सोमो वाजामिवासरत् स देवः कविनेशितो ओभिद्रोणानि धावति इन्दुरिन्द्राय मंहना शकुस्य वृषारथो व्यो वारेभिरर्षति गच्छन् वाजम् सहस्रिणम् एतन्त्रितस्य जोषणो हरिम् हिन्वन् चक्रीभिः इन्दुमिन्द्राय पीतये एतन्त्यम् हरितो दशमर्मृज्यन्ते अपस्युवाः याभर्मदाय शुम्भते एषस्य मानुषीष्वाश्चेनो न भिक्षुसीदति गच्छन् जारो न योषितम् एषस्य मद्यो रसो वचष्टे दिवः शिशुः यदिन्दुर्वारमावीशत् एषस्य पीतये सुतो हरिरर्षति धर्नसिः क्रन्दन् योनिमभिप्रियम्
आशुरर्षबृहन्मते परिप्रियेण धाम्ना यत्र देवागिति ब्रवन् परिष्कृण्वन्न निष्कृतम् जनाय जातयन्निशाः वृष्टिम् दिवः परिस्रव जुतगेति पवित्र आत्विषिन्दधा नवोजसा विचक्षाणो विरोचयन् अयम् स यो दिवस्परि रघुजामा पवित्र सिन्धो ऊर्मा व्यक्षरत् आविवासम् परावतो अथो अर्वावतः सुतः इन्द्राय सिच्यते मधु समीचीना आनोषत हरिम् हिन्वन्त्यद्रीभिः यो नावृतस्य सीदत पुरानो अक्रमेदभिविश्वामृधो वितर्षणिः शुम्भन्ति विप्रम् धीतिभिः आयोनिमरुणोरुहद्गमदिन्द्रम् वृषा आसुतः ध्रुवे सदसि सीदति नूनो रयम् महामिन्दोऽस्मभ्यम् सोम विश्वताः आपवस्वसहस्रिणम् विश्वा सोमपवमानद्युम्नानि इन्दवाभर विदाः सहस्रिणीरिषाः सनः पुनान आभर रयिम् स्तोत्रे सुवीर्यम् जडितुर्वर्धजा गिराः पुनान इन्दवाभर सोमद्विपर्ह संरयिम् वृषन्निन्दो न मुग्ध्यम् प्रयेगावो न भूर्न यत्त्वेषा अजासो अक्रमुः ध्वन्तः कृष्णामपत्वचम् सुवितस्य मनामहेति सेतुम् दुराव्यम् साह्वाम् सोदस्योमव्रतम् शृण्वे वृष्टेरीव स्वनः पवमानस्य शुष्मिणाः चलन्ति विद्युतो दिवि आपवस्वमहेमिषम् गोमदिन्दो हिरण्यवत् अश्वावद्वाचवत्सुतः सपवस्व विचर्षण आबहीरोदसी वृण उषा सूर्यो न रश्मिभिः परेणः शर्म यन्त्याधारया सोम विश्वताः सरा रसेव विष्टपम् जनयन् रोचनादिवो जनयन्नप्सु सूर्यम् वसा नोगा अपोहरीः एष प्रत्नेन मन्मना देवो देवेभ्यस्परि धारया पवते सुतः वावृधानायतोर्वये पवन्ते वाजसातये सोमाः सहस्रपाजसः नः प्रत्नमित्वयः पवित्रे परिषिच्यते क्रन्दन् देवाङ्गजीजनत् अभिविश्वा निवार्याभिदेवाङ्गृतावृथाः सोमः पुनानो अर्षति गोमन्नः सोमवीरपदश्वा पद्वाजवत्सुतः पवस्व बृहतीरिषाः यो अत्यजिव वृज्यते गोभिर्मदाय हर्यतः तङ्गीर्भिर्वा आसयामसि तन्नो विश्वा अपस्युभो गिरः शुम्भन्ति पूर्वथा इन्दुमिन्द्राय पीतये पुनानो याति हर्यतः सोमो गीर्भिः परिष्कृतः विप्रस्य मेध्यातिथेः पवमानविदारयिमस्मभ्यम् सोमसुश्रियम् इन्दो सहस्रवर्चसम् इन्दुरत्यो न वाजसृत्कनिक्रन्ति पवित्र यदक्षारति देवयुः पवस्व वाजसातके विप्रस्य गृणतो वृधे सोमरास्व सुवीर्यम्